वेदसे सुनवाम सोममरातीयतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसाज्वलन्तीं वैरोचिनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा उच्चपृथ्वी बहुलान उर्वी भवातोकायतनयाय शंयोः विश्वानि नो दुर्गाः जातवेदः सिन्धुन्ननावादुरितादिवर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं भोजविता तनूनां पृतनादिदगुं सहमानमुग्रमग्निगुं हुवेम परमासु सदत् सनः पर्षदति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच होतानव्यच्च सस्सि स्वाचाग्ने तनवं पिप्रय स्वास्मभ्यं च सौभागमाय जस्वः गोभिर्जुष्टमैजो निषिक्तान्तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकैर्मादयन्ताम् ॐ काचायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।